श्रीकेशवं कर्तलोद्धृत्रम्य पद्मं चन्द्रप्रभादिश दक्षिणपाञ्चन्यं मार्ताण्डकोटिरुज्ज्वल वामचक्रं वन्दे गदाधरमहं देवं सुरबृन्दवन्द्यं लक्ष्मीलक्ष्मणवक्षा नीलान्विताब्जधाण्ड लक्ष्मीलोलाभवैतवखेला माटूरिचन्नकेशवदेव हरि ओं देव्योवाच देवदेव महादेव त्रिकालज्ञमहेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरहितं लक्ष्मा श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यश्रवणं श्रवणाद्भुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्याद्गुह्यतमं परमं दुर्लभं सर्वदेवानां चतुष्पष्टेकलास्पदं पद्मादीनां बलांधानां निधीनां निच्छदायकं समस्तदेव्यसंसेव्या अनिमाद्यष्टसिद्धिदं किमत्र बह्नोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि समाहितमनाशृणुः अष्टोत्तरस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमिच्छुक्तं शक्तिस्तु भुवनेश्वरीं अङ्गन्यासकरन्यासम् इत्यादिप्रकीर्तिताः वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदाम् हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवतीं हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च अदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपदां बुद्धिमनगां हरिवल्लभाम् अशोकममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां भ्रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरां उदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रैणसौम्यां शुभप्रदां रूपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षरस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यन्दंसनं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बिनी सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वतीं श्रीलक्ष्मी च वरलक्ष्मीं प्रसन्न मम सर्वदा
कराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते नारायणी नमोऽस्तुते सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवतीं हरिवल्लभीं मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णोः प्रियसखीं देवीं नमामि अच्युत वल्लभाम्। ओम श्री महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीवत्सस्य आयुष्यमारोग्यमाविधात् धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्यः पापक्षुदपमृत्युपः भयशोकमनस्ताप नश्यन्तु मम सर्वदा। श्रिये जातः श्रियनिर्याय श्रियं वयो जरितृभ्यो दधातु श्रियं वसाना अमृतत्वमायन् भजन्ति सविता विदद्युन् श्रिय एवैनं तच्छ्रिया मा ददाति सन्ततमृचावहटृच् या एवं वेदा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीकेशवं करतलोद्धृतरम्यभद्मं चन्द्रप्रभादिशतु दक्षिणपाञ्चजन्यं मार्ताण्डकोटिरुचिरोज्ज्वलवामचक्रं वन्दे गदाधरमहं देवं सुरबृन्दवन्द्यं लक्ष्मी लक्ष्मणवक्षा नीलानिर्मिताब्जजाताण्डा लक्ष्मीलोला भववैधवखेला माटूरिचन्नकेशवदेवा कर्कटे पूर्वफल्गुन्यां तुलसी कारणोद्भवां पाण्ड्ये विश्वम्भरां गोदां वन्दे।